प्रारम्भं कुर्मः। ओम सरस्वती नमस्तुभ्यं। दिव्यांशी वदतु भवती। सरस्वती नमस्तुभ्यं। सर आवाज ढंग से नहीं आ रही। नहीं आ रही? पश्यतु, अभी आ रही है? ओम सरस्वती नमस्तुभ्यं। ओम सरस्वती नमस्तुभ्यं। वरदे कामरूपिणी। वरदे कामरूपिणी। विद्यारंभं करिष्यामि। विद्यारंभं करिष्यामि। सिद्धिर्भवतु मे सदा। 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 रत्नाकराधौतपदाम्। रत्नाकराधौतपदाम्। हिमालयकिरीटिनीम्। हिमालयकिरीटिनीम्। ब्रह्मराजर्षिरत्नाढ्याम्। ब्रह्मराजर्षिरत्नाढ्याम्। वन्दे भारतमातरम्। वन्दे भारतमातरम्। पठामि संस्कृतं नित्यम्। पठामि संस्कृतं नित्यम्। वदामि संस्कृतं सदा। वदामि संस्कृतं सदा। ध्यायामि संस्कृतं सम्यक्। ध्यायामि संस्कृतं सम्यक्। वन्दे संस्कृतमातरम्। वन्दे संस्कृतमातरम्। संस्कृतस्य प्रसाराय। संस्कृतस्य प्रसाराय। नैजं सर्वं ददाम्यहम्। नैजं सर्वं ददाम्यहम्। सुन पा रहे हैं? हरि ओम। नहीं, अटक रही है। नैजं सर्वं ददाम्यहम्। नैजं सर्वं ददाम्यहम्। संस्कृतस्य सदा भक्तो। संस्कृतस्य सभक्तो। सदा भक्तो। संस्कृतस्य सदा भक्तो। वन्दे संस्कृतमातरम्। वन्दे संस्कृतमातरम्। वन्दे संस्कृतमातरम्। संस्कृतस्य कृते जीवन्। संस्कृतस्य कृते जीवन्। संस्कृतस्य कृते यजन्। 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 आत्मानम् आहुतं मन्ये। आत्मानम् आहुतं। आहुतं मन्ये। आत्मानम् आहुतं मन्ये। आवाज अटक रही है। आत्मानम् आहुतं मन्ये। आत्मानम् आहुतं आहुतं मन्ये। आहुतं मन्ये। वन्दे संस्कृतमातरम्। वन्दे संस्कृतमातरम्। अस्तु, सर्वेभ्यः नमस्कारः। सर्वेभ्यः स्वागतम्। वयं ह्यस्तनकक्षायां किं किं पठितवन्तः तस्य किञ्चित् पुनस्मरणं कुर्मः। अत्र तत्र कुत्र अन्यत्र सर्वत्र एकत्र। अमूल्या जी, भवती वक्तुं शक्नोति? अत्र तत्र कुत्र अन्यत्र सर्वत्र एकत्र वदतु। अत्र तत्र कुत्र अन्यत्र सर्वत्र एकत्र। शोभनम्। दिव्यांशी जी?
दिव्यांशी जी भवती वक्तुं अत्र तत्र हम्म, अत्र तत्र कुत्र अन्यत्र सर्वत्र एकत्र। शोभनम्। अद्य वयम् अग्रे पठामः। सः गणेशः सः गणेशः तस्य पिता शिवः तस्य पिता शिवः। सः गणेशः तस्य पिता शिवः। कस्य पिता शिवः? तस्य पिता शिवः। सः गणेशः तस्य माता पार्वती तस्य माता पार्वती। कस्य माता पार्वती? तस्य माता पार्वती। सः तस्य सः तस्य। कः कस्य। कार्तिकेयः सः गणेशः तस्य अग्रजः कः? तस्य अग्रजः कार्तिकेयः। समीर जी वदतु। सः कः? सः गणेशः तस्य पिता कः? तस्य पिता शिवः। उत्तमम्। तस्य माता का? तस्य माता पार्वती। उत्तमम्। कस्य अग्रजः कार्तिकेयः? तस्य अग्रजः कार्तिकेयः। उत्तमम्। सः तस्य सः तस्य तस्य। कः कस्य? कः कस्य कस्य? सा रचना सा रचना। का रचना? सा रचना। तस्याः पतिः मुकेशः तस्याः पतिः मुकेशः। कस्याः पतिः मुकेशः? दिव्यांशी कस्याः पतिः मुकेशः? हाँ अमूल्या भवती वदतु। कस्याः पतिः मुकेशः? तस्य पति मुकेशः। तस्याः पतिः मुकेशः। उत्तमम्। तस्याः पुत्री अनया तस्याः पुत्री अनया। कस्याः पुत्री अनया? तस्य पुत्री अनयः। अनया। अनया तस्याः पुत्री अनया। अनया। रचना अस्ति रचना। तो रचना जननी अस्ति जननी माता अम्बा। तो पुत्री का अस्ति अनया। तो तस्याः पुत्री अनया। कस्याः? रचनायाः पुत्री अनया अस्ति। अस्तु। ओके सर। तस्याः पुत्रः अध्यात्मः। कस्याः पुत्रः अध्यात्मः? तस्य पुत्रः अद्यामः। तस्याः पुत्रः अध्यात्मः। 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 उत्तमम्। कस्याः पुत्रः अध्यात्मः? तस्यः पुत्रः अध्यायमः। अध्यात्मः। अधिधनात्मः। अध्यात्मः। अध्यात्मः। उत्तमम्। का कस्याः? सा तस्याः। सा तस्याः। सा कस्याः। तस्याः। का कस्याः। का कस्याः। कस्याः। उत्तमम्। इदानीं पश्यामः। रामः रामस्य पिता दशरथः। रामस्य पिता
दशरथः कस्य पिता दशरथः रामस्य तस्य पिता दशरथः उत्तमं रामः रामस्य रामः रामस्य रामस्य कृष्णः कृष्णस्य कृष्णस्य गणेशः गणेशस्य लवः लवस्य लवस्य अर्जुनः अर्जुनस्य अर्जुनः अर्जुनस्य मेघनादः मेघनादस्य मेघनादः मेघनादस्य उत्तमं रामः रामस्य कृष्णः कृष्णस्य गणेशः गणेशस्य लवः लवस्य अर्जुनः अर्जुनस्य मेघनादः मेघनादस्य मेघनादस्य मेघनादः मेघनादस्य उत्तमं दिव्यांसी भवती वदतु माधवः माधवस्य माधवः माधवस्य राजसः राजस्य राजसस्य राजसः राज- राजसस्य समर्थः समर्थस्य अर्णवः अर्णवस्य राजेश्वरः राजेश्वरस्य पुष्पजितः पुष्पजितस्य उत्तमम् रामः रामस्य रामस्य पिता दशरथः कस्य पिता दशरथः रामस्य पिता दशरथः समीर जी कृष्णः पिता वसुदेवः कस्य पिता वसुदेवः कृष्णः पिता वसुदेवः कृष्णस्य पिता वसुदेवः कृष्णस्य पिता वसुदेवः कस्य पिता दशरथः रामस्य पिता दशरथः उत्तमं कस्य पिता वसुदेवः कृष्णस्य पिता दशरथः कृष्णस्य पिता कः वसुदेवः कस्य पिता वसुदेवः कृष्णस्य पिता वसुदेवः उत्तमम् अमूल्या भवती वदतु कस्य पिता शिवः गणेशस्य पिता शिवः उत्तमं कस्य पिता रामः रामस्य पिता दशरथ कस्य पिता रामः पिता रामः लवस्य पिता रामः उत्तमं दिव्यांसी कस्य पिता पाण्डुराजः अर्जुनस्य पिता पाण्डुराजः शोभनं कस्य पिता रावणः मेघनाथस्य पिता रावणः उत्तमम् अत्र पिता पुत्र संबंधः अस्ति कः संबंधः अस्ति पिता पुत्र संबंधः यत्र पिता पुत्र संबंधः अथवा पति पत्नी संबंधः अथवा भ्राता भगिनी संबंधः भवति इत्यादि संबंधवाचकाः शब्दाः यत्र भवन्ति तत्र षष्ठी विभक्तिः भवति रामः रामस्य एवं विद्यालयः विद्यालयस्य अस्तु अग्रे पुत्रः पुत्र संबंधः रामः पुत्रः दशरथः रामस्य पिता दशरथः दशरथस्य पुत्रः रामः इदानीं किञ्चित् विपरीतं कुर्मः कस्य पुत्रः रामः दशरथस्य पुत्रः रामः कस्य पुत्रः रामः समीर महोदय कस्य पुत्रः रामः दशरथस्य पुत्रः रामः कस्य पुत्रः कृष्णः वासुदेवस्य पुत्रः कृष्णः वासुदेवः नहीं वसुदेव वसुदेवस्य वसुदेवस्य पुत्रः कृष्णः यदि भवान् वासुदेव वदति वासुदेव भगवान् कृष्णः एव अस्ति कृष्णस्य एव बहूनि नामानि सन्ति
कृष्णस्य एकं नाम वासुदेवः अस्ति। किमर्थम् अस्ति जानाति? वसुदेवस्य पुत्रः अस्ति भगवान् कृष्णः, अतः तस्य नाम वासुदेवः अपि अस्ति। अस्तु, तर्हि अस्तु। वसुदेवस्य पुत्रः कृष्णः। कस्य पुत्रः कृष्णः? वसुदेवः देवस्य पुत्रः कृष्णः। उत्तमम्। अमूल्ये कस्य पुत्रः गणेशः? तस्य पुत्रः गणेशः। शोभनं। कस्य पुत्रः लवः? रामस्य पुत्रः लवः। शोभनं। दिव्यांशी कस्य पुत्रः अर्जुनः? हरि ओम। दिव्यांशी शृणोति? कस्य पुत्रः अर्जुनः? पाण्डुराजस्य पुत्रः अर्जुनः। कस्य पुत्रः मेघनादः? रावणस्य पुत्रः मेघनादः। उत्तमम्। अत्र वयं पश्यामः, अत्र पिता, रामस्य पिता दशरथः, दशरथस्य पुत्रः रामः, विपरीतम् अभवत्। अतः द्वयोः मध्ये कः सम्बन्धः अस्ति? पिता पुत्र सम्बन्धः अस्ति। तो यस्य सम्बन्धः अस्ति तस्य षष्ठी विभक्तिः भवति। अस्तु, यथा रामस्य पिता अस्ति। कस्य पिता अस्ति? रामस्य। अतः रामस्य पिता दशरथः अस्ति, रामस्य दशरथेन सह पिता संबंधः, पितृसंबंधः अस्ति, अतः रामः अत्र षष्ठी विभक्ति रामस्य इति भवति। कृष्णः कृष्णस्य, गणेशः गणेशस्य एवं। अग्रे वयं पश्यामः, अत्र दशरथस्य पुत्रः रामः, दशरथस्य रामेण सह पुत्र संबंधः अस्ति, अतः यस्य संबंधः अस्ति तस्य षष्ठी विभक्तिः भवति। अतः अत्र दशरथस्य पुत्रः रामः, वसुदेवस्य पुत्रः कृष्णः इति अभवत्। अस्तु, स्पष्टम् अस्ति? स्पष्टम्? यस सर। आम्, ओम इति वदतु। अस्तु, ओके वदति? ओके मा वदतु। किं वदतु? अस्तु। अस्तु। आम्, अस्तु। अस्तु। अग्रे वयं पश्यामः, लेखकाः भवन्ति, पुस्तकानि भवन्ति, पुस्तकं पुस्तके पुस्तकानि बहुवचनं, ग्रन्थः ग्रन्थाः भवन्ति। तर्हि प्रत्येकं ग्रन्थस्य, प्रत्येकं पुस्तकस्य कश्चित् लेखकः भवति। अस्तु, तर्हि अत्रापि सम्बन्धः भवति। पंचतंत्रम् इति एकं पुस्तकं, तस्य लेखकः विष्णुशर्मा इति। अतः पंचतंत्रम् इति पुस्तकेन सह विष्णुशर्मा लेखकस्य सम्बन्धः अस्ति, लेखकसम्बन्धः। अतः अत्रापि षष्ठी अस्ति। तो पंचतंत्रस्य लेखकः विष्णुशर्मा। पंचतंत्रं पंचतंत्रस्य, गोदानं गोदानस्य, महाभाष्यं महाभाष्यस्य, महाभारतं महाभारतस्य, रामायणं रामायणस्य, मेघदूतं मेघदूतस्य। अस्तु, पंचतंत्रस्य लेखकः विष्णुशर्मा। कस्य लेखकः विष्णुशर्मा समीर महोदय? पंचतंत्रस्य लेखकः विष्णुशर्मा। उत्तमम्। गोदानस्य लेखकः कः? गोदानस्य लेखकः प्रेमचन्दः। प्रेमचन्दः। महाभाष्यस्य लेखकः कः अमूल्ये? महाभाष्यस्य लेखकः कः? पतंजलि। महाभाष्यस्य लेखः लेखकः लेखकः लेखः लेखन, तत्र वर्णत्रयम् अस्ति, अक्षरत्रयम्। लेखक लेखकः लेखकः। महाभाष्यस्य लेखकः पतंजलिः। महाभारतस्य महाभारतस्य नास्ति महोदय, महाभाष्यम् एकः ग्रन्थः अस्ति, व्याकरणशास्त्रस्य महान् ग्रन्थः, तस्य नाम अस्ति
महाभाष्यम। महाभाष्यस्य लेखकः या लेखकः पतञ्जलि। पतञ्जलि नास्ति। भवती आंग्ल भाषां पठति अतः पतञ्जलि इति वदन्ति अंग्रेजी में। पतञ्जलि नास्ति, पतञ्जलिः अस्ति। योगा वदन्ति, योगा योगा नास्ति, योगः अस्ति, योगः। रामायण इति वदन्ति, रामायण रामायण नास्ति, रामायणम् अस्ति। अतः अतः किं पठनीयं? संस्कृतं पठनीयं, तदा ज्ञानं भवति मूलशब्दः का। अतः पतञ्जलि पतञ्जलि सर्वे वदन्ति, पतञ्जलि कोऽपि शब्दः नास्ति, पतञ्जलिः इति शुद्धः शब्दः। अस्तु अस्तु। महाभाष्यस्य लेखकः कः? महाभाष्यस्य लेखकः पतञ्जलिः। पतञ्जलिः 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 पतञ्जलि। पश्यतु, अंजलिः भवति, अंजलि अंजलि, एतत् अंजलि अस्ति। एषा अंजलि से जिनका जन्म हुआ उनका नाम है पतंजलि। तो महर्षि पतंजलि जो हैं, उनके जन्म की जब हम कथा सुनते हैं, जन्म वृत्तांत क्या है, तो पततः अंजलिना यस्मात् इति पतंजलि, ऐसा व्याकरण शास्त्र में पतंजलि शब्द की व्युत्पत्ति है, व्याख्या है कि पतंजलि कैसे उनका नाम पड़ा। जैसे हमने अभी उदाहरण के लिए आपके लिए किम वसुदेवस्य पुत्रः, वसुदेवस्य अपत्यम पुमान वासुदेवः इति। वसुदेव जी के पुत्र होने के कारण भगवान कृष्ण का नाम वासुदेव है। ऐसे ही पतंजलि क्यों नाम है, तो पतति अंजलिना यस्मात् सह पतंजलि, जो अंजलि से जिनका जन्म हुआ, जो अंजलि से जन्म होकर के ऐसे पृथ्वी में गिरे, उनका नाम पतंजलि, तो पतंजलि नहीं है। ठीक है। महाभारतस्य लेखकः कः? महाभारतस्य लेखकः व्यासः। महाभारतस्य लेखकः व्यासः। उत्तमम्। महाभारतस्य लेखकः व्यासः। शोभनम्। दिव्यांशी, कस्य लेखकः वाल्मीकिः? रामायणस्य लेखकः वाल्मीकिः। कस्य लेखकः कालिदासः? मेघदूतस्य लेखकः कालिदासः। उत्तमम्। इदानीं वयम् एकम् एकं वाक्यं वदामः, कस्य लेखकः कः। यथा बहुग्रन्थाः सन्ति, पुस्तकानां लेखकाः भवन्ति खलु। अतः कस्य ग्रन्थस्य कः लेखकः अस्ति वयं जानीमः। समीर जी, भवान जानाति किसी बुक का नाम, ग्रंथ का नाम, किसी काव्य का नाम, महाकाव्य का नाम, किसी नाटक का नाम? रामचरितमानस। मानसस्य लेखकः तुलसीदासः। उत्तम, ऐसा बोले, श्री रामचरितमानसस्य लेखकः तुलसीदासः। शोभनम्। दिव्यांशी जी, भवती जानाति? गोदान, अच्छा वो तो यहाँ है। वदतु वदतु, चिन्तयतु। जानाति वा कोऽपि? यथा श्रीमद्भगवद्गीता अस्ति, श्रीमद्भागवतम् अस्ति, श्रीमद्भागवतस्य लेखकः कः? दिव्यांशी, श्रीमद्भागवतस्य लेखकः कः?
जानाति है? जानाति वा? श्रीमद्भागवतस्य लेखकः कः? दिव्यांशी शृणोति वा? जी। श्रीमद्भागवत जी के लेखक का नाम पता है आपको? श्रीमद्भागवतस्य लेखकः वेदव्यासः। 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 अस्तु, उत्तमम्। इदानीं स्त्रीलिङ्गे उमा, उमायाः पतिः शिवः। पुल्लिङ्गे रामः, रामस्य। नपुंसकलिङ्गे महाभारतं, तर्हि महाभारतस्य। रामायणं, रामायणस्य। इदानीम् आकारान्त स्त्रीलिङ्ग शब्दः अस्ति उमा, तर्हि उमायाः पतिः शिवः। कस्याः पतिः शिवः? उमायाः पतिः शिवः। उमा, उमायाः। सीता, सीतायाः। सुभद्रा, सुभद्रायाः। कौसल्या, कौसल्यायाः। अहल्या, अहल्यायाः। सत्यभामा, सत्यभामायाः। दिव्यांशी वदतु उमा, उमायाः। उमा, अमूल्ये भवती शृणोति? वदतु उमा, उमायाः, उमायाः। अग्रे सीता, सीतायाः। सुभद्रा, सुभद्रायाः। कौसल्या, कौसल्यायाः। अहल्या, अहल्यायाः। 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 सत्यभामा, सत्यभामायाः। उत्तमम्। दिव्यांशी शीला, शीला, शीलायाः। शीला, समीर जी। शीला, शीलायाः। अग्रे वदतु। रचना, रचनायाः। रचना, रचना नहीं, रचना। रचना, रचनायाः। कल्पना, कल्पना, कल्पनायाः। अर्चना, अर्चना, अर्चनायाः। उज्ज्वला, उज्ज्वलायाः। वरदा, वरदायाः। उत्तमम्। उमा, उमायाः पतिः शिवः। कस्याः पतिः शिवः? उमायाः पतिः शिवः। कस्याः पतिः शिवः? अमूल्ये, कस्याः पतिः शिवः? उमायाः पतिः शिवः। कस्याः पतिः रामः? सीतायाः पति रामः। कस्याः पतिः अर्जुनः? सीतायाः पति अर्जुनः। पतिः, पतिः अर्जुनः। उत्तमम्। दिव्यांशी कस्याः पतिः दशरथः? कौसल्यायाः पतिः दशरथः। पतिः। कौसल्यायाः पतिः दशरथ। कौसल्यायाः पतिः दशरथः। उत्तमम्। कस्याः पतिः गौतमः? अहल्यायाः पतिः गौतमः। कस्याः पतिः कृष्णः? समीर जी, कस्याः पतिः कृष्णः? सत्यभामायाः पतिः कृष्णः। उत्तमम्। राधा पतिः कृष्णः। कस्याः पतिः कृष्णः? राधायाः पतिः कृष्णः।
राधायाः पतिः कृष्ण उत्तमम् इदानीं पतिः पत्नी शिवस्य पत्नी उमा विपरीतं कुर्मः शिवस्य पत्नी उमा कस्य पत्नी उमा समीर जी कस्य पत्नी उमा शिवस्य पत्नी उमा कस्य पत्नी सीता रामस्य पत्नी सीता उत्तमं सीता सीता अमूल्ये कस्य पत्नी सुभद्रा अर्जुनाय अर्जुनस्य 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 पत्नी सुभद्रा सुभद्रा न सुभद्रा सुभद्रा पत्नी न पत्नी दीर्घ इकार अर्जुनस्य पत्नी सुभद्रा अर्जुनस्य पत्नी सुभद्रा उत्तमं कस्य पत्नी कौशल्या दशरथस्य पत्नी कौशल्या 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 दशरथस्य पत्नी कौशल्या दशरथस्य पत्नी कौशल्या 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 उत्तम दिव्यांशी कस्य पत्नी अहल्या गौतमस्य पत्नी अहल्या कस्य पत्नी सत्यभामा कृष्णस्य पत्नी सत्यभामा शोभनम् इदानीं दीर्घ इकारान्त स्त्रीलिंग शब्दान् पठामः यथा कुन्ती अत्र आकारान्त स्त्रीलिंग शब्दः अस्ति आ उमा सीता आ अत्र किं भवति उमा उमायाः अकारान्त पुल्लिंग शब्दः अस्ति शिवः अत्र किं भवति शिवः व अ राम आ अर्जुन न आ अत्र शिवः शिवस्य रामः रामस्य एवं भवति यत्र आ अस्ति स्त्रीलिंग शब्द उमा सीता शिवः रामः पुल्लिंग शब्दः उमा सीता इत्यादि शब्दाः स्त्रीलिंग शब्दः आकारान्त स्त्रीलिंग शब्दः अत्र किं भवति उमायाः उमायाः भवति अस्तु इदानीम् ईकारान्त स्त्रीलिंग शब्दः कुन्ती इति तर्हि किं भवति कुन्त्याः कुन्त्याः पुत्रः अर्जुनः कुन्ती कुन्त्याः माद्री माद्र्याः पार्वती पार्वत्याः कैकेयी कैकेय्याः कैकेयी कैकेय्याः गान्धारी गान्धार्याः मंदोदरी मंदोदर्याः कुन्ती कुन्त्याः समीर जी कुन्ती कुन्त्याः माद्री माद्र्याः पार्वती पार्वत्याः कैकेयी कैकेय्याः उत्तमम् अमूल्य गान्धारी गान्धार्याः गान्धारी गान्धार्याः मंदोदरी मंडोदर्याः उत्तमम् स्वाति स्वातीयाः स्वात्स्याः स्वात्यायाः स्वात्याः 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 हाँ दिव्यांशी अश्विनी अश्विन्याः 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 माधुरी अश्विन्याः माधुर्याः केतकी केतक्याय केतक्याः केतक्याः केतक्यायाः केतक्याः केतक्याः चिन्मयी चिन्मयाः चिन्मय्याः मीनाक्षी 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 मीनाक्ष्याः मीनाक्ष्याः
उत्तमम्। माद्री, माद्र्याः पुत्रः नकुलः। कस्याः पुत्रः नकुलः? हाँ, समीर महोदय, कस्याः पुत्रः नकुलः? माद्रायाः पुत्रः नकुलः। माद्र्याः पुत्रः नकुलः। कस्याः पुत्रः अर्जुनः? कुन्त्याः पुत्रः अर्जुनः। उत्तमम्। कस्याः पुत्रः गणेशः? पार्वत्याः पुत्रः गणेशः। उत्तमम्। अमूल्ये, कस्याः पुत्रः भरतः? कैकेय्याः पुत्रः भरतः। शोभनम्। कस्याः पुत्रः दुर्योधनः? गान्धार्याः पुत्रः दुर्योधनः। दुर्योधनः। शोभनम्। कस्याः पुत्रः मेघनादः? मेघन माण्डोदर्यः पुत्रः मेघनादः। मंदोदरी। मण्डोदरी। उदरं यस्या सा मंदोदरी। मंदम उदरम यस्या सा मंदोदरी। मंदोदर्याः पुत्रः मेघनादः। कस्याः पुत्रः मेघनादः? मण्डोदर्यः पुत्रः मेघनादः। उत्तमम्। मेघनादः किमर्थमस्ति तस्य नाम जानाति? मेघः भवति का? मेघः, आकाशे मेघः भवति। मेघः किं करोति? नादं करोति। नादः अर्थात् शब्दः। तो मेघ द्वारा नादः, मेघाः किं कुर्वन्ति? गर्जनां कुर्वन्ति। यदा वृष्टिकालः भवति श्रावणमासे, श्रावणमासे किं भवति? श्रावणमास अर्थात् आङ्ग्लभाषया वदामः चेत् जुलै अगस्त मास, श्रावण भाद्रपद मास किं भवति? वृष्टिकालः भवति, वर्षा ऋतुः भवति। आकाशे मेघाः भवन्ति, मेघाः गर्जन्ति, नादं कुर्वन्ति। अतः यः रावणः अस्ति तस्य पत्नी मंदोदरी अस्ति। रावणस्य पुत्रः मेघनादः अस्ति, मंदोदर्याः पुत्रः मेघनादः अस्ति। तो सः मेघनादः कथं गर्जनां करोति स्म, कथं शब्दं करोति स्म? सः अत्यन्तं बलवान् आसीत्, बलवान्, पराक्रमी, शूरः, वीरः। अतः सः मेघः यथा नादं करोति तथा सः अपि यदा रणांगणं गच्छति स्म, युद्धक्षेत्रं, तदा सः मेघसदृशं नादं करोति स्म, शब्दं करोति स्म। अतः तस्य नाम मेघनादः इति। अत्र प्रत्येकं शब्दस्य अर्थः भवति, एवमेव नाम न भवति। अतः अस्माकं भारतीयपरम्परायां नामकरणसंस्कारस्य परम्परा अस्ति। सम्पूर्ण मानव मंगलं कर्तुं, कल्याणाय, क्षेमाय, योगाय, सन्मंगलाय विधानम् अस्ति। कीदृशं विधानं? संस्कार विधानं। संस्काराः किं कुर्वन्ति? संस्काराः विकारान् दूरीकरोति, सद्गुणान् पोषयति, दुर्गुणान् अपहरति। यः लघु बालः भवति तस्य संस्कारः भवति। अतः 16 संस्काराणां विधानम् अस्ति अस्माकं सनातन परम्परायां, भारतीय परम्परायां। मानवस्य जन्मनः पूर्वम् अपि संस्कारः भवति। मानवस्य यदा मृत्युः भवति, मनुष्यस्य मृत्युः अनन्तरम् अपि संस्कारः भवति। मृत्यु अनन्तरं संस्कारः, जन्मतः पूर्वं संस्कारः, मध्येपि संस्कारः। अतः मनुष्यस्य जन्मतः पूर्वम् आरभ्य मृत्युः अनन्तरपर्यन्तं संस्काराणां विधानम् अस्ति। तो संस्कारः किमर्थं? संस्कारस्य किं प्रयोजनं, किम् उद्देश्यं? संस्कारः किं करोति? संस्करोति, सद्गुणान् पोषयति, दुर्गुणान् दूरीकरोति, विकारान् दूरीकरोति, सद्गुणान्, सद्गुणानाम् आधानं करोति। अतः संस्कारः। अतः अस्माकं
षोडश संस्काराः सन्ति। अतः वयं षोडश संस्काराणां महत्त्वं पठामः। षोडश संस्काराणां विधानं कीदृशम् अस्ति, प्रत्येकं संस्कारस्य कीदृशं महत्त्वम् अस्ति, तदर्थं वयं स्वस्य संस्काराणां विषये, संस्कारस्य या परंपरा अस्ति तस्याः परंपरायाः विषये अवश्यं पठामः। अस्तु, यथा अत्र नकुलः अस्ति, अर्जुनः, गणेशः, गणेशः अर्थात गणानाम् ईशः, भरतः अस्ति, भरतस्य नाम्ना भारतं, शकुन्तला एका महर्षि कर्णः एकः अस्ति, तस्य पुत्री अस्ति शकुन्तला, तस्याः पुत्रः भरतः, तस्य पिता दुष्यन्तः, तस्य नाम्ना अपि अस्माकं देशस्य नाम भारतम् इति अभवत् इति अपि एका कथा। तो एवं प्रत्येकं शब्दस्य अर्थः, तथैव दुर्योधनः, मेघनादः, भरतः, अर्जुनः, अतः प्रत्येकं शब्दस्य व्यापकः अर्थः भवति, विस्तृतः अर्थः। अस्तु, अग्रे पठामः। इदानीं क्रियापदानि पठामः। मम ध्वनि श्रूयते? सुन पा रहे हैं? जी जी सुन पा रहे हैं। अस्तु, इदानीं पश्यन्तु, समर्थः अस्ति, समर्थ, क्रियापदानि अर्थात पदम अर्थात शब्दः, पदम मीन्स शब्दः, पदम पदे पदानि अर्थात बहुवचनम, पदानि, क्रियापदानि, क्रियां यदा वयं क्रियां कुर्मः तो क्रियाणां शब्दाः सन्ति, क्रियाशब्दाः, क्रियापदानि इति, वर्ब इति आङ्ग्लभाषया वयं वदामः। तो गच्छति, आगच्छति, गच्छति, आगच्छति, पश्यति, उपविशति, उत्तिष्ठति, एवं भिन्न भिन्न क्रियापदानि। करोति, लेखनं करोति, पठनं करोति, पाठनं करोति, करोति। गच्छति, गोइंग, गमन क्रियां करोति। आगच्छति, कमिंग इति वदामः वयम् आङ्ग्लभाषायां। पश्यति, सीन इति वदामः, पश्यति। उपविशति, उत्तिष्ठति, एवं गच्छति। कः गच्छति? समर्थः गच्छति। समर्थः किं करोति? समर्थः गच्छति। समर्थः किं करोति? समर्थः आगच्छति। अर्णवः, अर्णवः किं करोति? अर्णवः पश्यति। समर्थः किं करोति? समर्थः उपविशति। समर्थः किं करोति? समर्थः उत्तिष्ठति। समीर जी, समर्थः किं करोति? समर्थः गच्छति। गच्छति। समर्थः किं करोति? समर्थः आगच्छति। शोभनम्। अमूल्ये, अर्णवः किं करोति? अर्णव, अर्णवः अर्णवः पश्यति। अर्णवः पश्यति, पश्यति। समर्थः किं करोति? समर्थः उपविशति, उपविशति, उपविशति। समर्थः किं करोति? समर्थः उत्तिष्ठति, उत्तिष्ठति। दिव्यांशी, अर्णवः किं करोति? अर्णवः पश्यति। समर्थः किं करोति? समर्थः उपविशति। उपविशति न, उपविशति, उपविशति। समर्थः किं करोति? उपविशति। समर्थः किं करोति? समर्थः उत्तिष्ठति। उत्तिष्ठति। तत्र तकारस्य द्वित्वम्, अर्धतकारः पूर्णतकारः, अतः उत्तिष्ठति, उत्तिष्ठति, उत्तिष्ठति। उत्तमं। गच्छति, आगच्छति। अत्रापि गच्छति चकारः अर्धं, छकारः पूर्णम्, अतः गच्छति, आगच्छति,
पश्यति उपविशति उत्तिष्ठति। अस्तु इदानीं साईराजः साईराजः किं करोति समीरः साईराजः किं करोति साईराजः पठति। अग्रे पुनः साईराजः किं करोति साईराजः लिखति। लिखति। हाँ दिव्यांशी अर्णवः किं करोति अर्णवः योगासनं करोति। शोभनम्। अमूल्ये अर्णवः किं करोति अर्णवः खदाति खादति नहीं खादति अर्णवः खादति अर्णवः खादति खादति न खादति क ख खादति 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 न का नास्ति ख अस्ति क ख तत्र किञ्चित् बलं ददातु क ख खादति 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 अर्णवः खादति अर्णवः किं करोति अर्णवः खादति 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 समर्थः किं करोति समर्थः पिबति उबति पिबति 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 नहीं पिबति पिबति खादति पिबति समस्य पिबति ओहो समर्थः पिबति समर्थः पिबति समर्थः समर्थः उच्चारणं शुद्धीकरोतु। अस्तु अग्रे गायति गायति वरदा किं करोति वरद गायति गायति न गायति त थ गायति गायति वरद गायति गायति थी नास्ति त अस्ति त ति गायति गायति वरदा किं करोति वरदा गच्छति वरदा गच्छति वरदा आगच्छति वरदा आगच्छति आगच्छति ति वरदा आगच्छति वरदा उत्तिष्ठति वरदा उत्तिष्ठति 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 जयश्री खादति जयश्री किं करोति जयश्री खादति उत्तमम्। इदानीं पठामः कति क्रियापदानि गच्छति आगच्छति किञ्चित् स्मरणं कुर्मः वा स्मरामः कति क्रियापदानि वयं स्मर्तुं शक्नुमः किञ्चित् इदानीम् एकां क्रीडां कुर्मः। अस्तु गच्छति आगच्छति पश्यति उपविशति उत्तिष्ठति पठति लिखति करोति खादति पिबति गायति। अस्तु वदतु कः वदति क्रियापदानि गच्छति आगच्छति पश्यति अपश्यति उपविशति उत्तिष्ठति पठाति पठति पठाति नहीं पठति पठति लिखति योगना योगा योग योगासनं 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 करोति खादति पिबति नहीं खादति खादति पिबति पिबति। उत्तमम्। हाँ दिव्यांशी गायति गच्छति आगच्छति उत्तिष्ठति खादति उत्तिष्ठति न उत्तिष्ठति ठ उत्तिष्ठति उत्तिष्ठति खादति। उत्तमं जी। समीर महोदय भवान् अपि एकवारं वदति वा गच्छति आगच्छति क्रियापदं वदतु समर्थः गच्छति समर्थः आगच्छति अर्णवः पश्यति समर्थः उपविशति किं करोति कः किं करोति पश्यतु एकवारम्। अस्तु समर्थः किं करोति
समर्थः गच्छति समर्थः आगच्छति अर्णवः किं करोति अर्णवः पश्यति समर्थः किं करोति समर्थः उपविशति समर्थः उपविशति वदति चेत प को आधा खा जाते हैं हम आधा बोलते हैं तो उप प पूर्णम अस्ति न वा क ख ग घ प उपविशति ऐसा होना चाहिए उपविशति अस्तु समर्थः उपविशति समर्थः उत्तिष्ठति उत्तमम् हाँ इदानीं कः वदति अमूल्ये भवती वदतु अमूल्ये साईराजः किं करोति साईराजः पठाति पठति साईराजः पठति पठति पठ धातु अस्ति पठ धातु से पठति शब्द बनता है लिख धातु से लिखति बनता है ठीक है पठाति नास्ति पठति अस्ति पठति साईराजः पठति साईराजः लिखति अर्णवः किं करोति अर्णवः योगस्नान करोति स्नानं न करोति रे स्नानं न करोति आसनं करोति आसनं योगासनः करोति योगासनं करोति अर्णवः किं करोति अर्णवः योगासनः करोति अरे अर्णवः न करोति अधुना अर्णवः खादति अग्रे अर्णवः किं करोति अर्णवः खादति समर्थः पिबति समर्थः पिबति समर्थः पिबति समर्थः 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 नहीं था समर्थ पोर्टल नहीं सुना आपने समर्थ पोर्टल से एडमिशन होता है आजकल यूनिवर्सिटी में कि नहीं समर्थ पोर्टल उसका नाम समर्थ है समर्थ पिबति समर्थ पिबति अस्तु अग्रे दिव्यांशी वदतु वरदा किं करोति वरदा गायति अग्रे वदतु वरदा गच्छति वरदा आगच्छति जयश्री उत्तिष्ठति जयश्री खादति उत्तमम् इदानीं वयं संख्यां वदामः संख्यां नंबर्स एकं द्वे त्रीणि चत्वारि पञ्च षट् सप्त अष्ट नव दश अस्तु पुनः एकवारम् एकं द्वे त्रीणि चत्वारि पञ्च षट् सप्त अष्ट नव दश उत्तमं समीर जी वदतु एकं द्वे त्रीणि चत्वारि चत्वारि पञ्च षट् सप्त अष्ट नव दश
दिव्यांशी एकं द्वे त्रीणि चत्वारि पञ्च षट् सप्त अष्ट नव दश दश विंशतिः दिव्यांशी वदतु विंशतिः विंशतिः त्रिंशत् त्रिंशत् चत्वारिंशत् चत्वारिंशत् पञ्चाशत् पञ्चाशत् षष्टिः षष्टिः सप्ततिः सप्ततिः अशीतिः अशीतिः नवतिः नवतिः शतम् शतम् अमूल्ये वदतु संख्याम् एकं द्वे त्रीणि चत्वारि पञ्च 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 षष्ट षट् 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 हलन्त्यम् अस्ति ट हलन्त्यम् अर्थात् अर्ध अर्धवर्ण हाफ षट् षट् सप्त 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 अष्ट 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 नव नव दश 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 विंशतिः विंशतिः त्रिंशत् त्रिंशत् चत्वारिंशत् चत्वारिंशत् पञ्चाशत् पञ्चाशत् षष्टिः षष्टिः सप्ततिः सप्ततिः अशीतिः अशीतिः नवतिः नवतिः शतम् शतं शतं तं शतम् शतं अभ्यासं कुर्मः एकम् एकं त्रीणि चत्वारि उत्तमम् नव नव षट् न कः जानाति यः जानाति सः वदतु पञ्च पञ्च अग्रे अष्ट अष्ट उत्तमम् चत्वारि चत्वारि शोभनम् द्वे द्वे पञ्च पञ्च जी कति षष्ट षट् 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 इदानीं दूरभाषसङ्ख्यां वदामः मोबाइल नंबर भवति संस्कृतेन कथं भवति अहं वदामि स्वसङ्ख्यां 9 7 5 षट् 0 7 षट् 9 षट् 5 अत्र लिखिता अस्ति संख्या 8 8 षट् 0 1 4 4 5 1 9 द्वितीयां संख्यां कः वदति समीर जी वदतु द्वितीयां संख्यां वदतु दूरभाषसङ्ख्यां पठतु दूरभाषासङ्ख्यायां पठतु दूरभाषसङ्ख्यां पठतु दूरभाषसङ्ख्यायां पठतु पठतु एकां संख्यां अपना बता दूं अत्र एकवारं पश्यतु आप एक बार बता दीजिए आचार्य अस्तु वदतु चिन्ता नास्ति स्वसङ्ख्यां वदतु 7 7 2
त्रय अष्ट चत्वारि नव चत्वारि चत्वारि त्रीणि अस्ति, त्रय न त्रीणि। त्रीणि। अमूल्य वदतु, नंबर वदतु। वदति अमूल्य? नहीं सर, रिमेम्बर, आई विल रिमेम्बर नेक्स्ट टाइम। रिमेम्बर नेक्स्ट। ओके, दिव्यांशी कोई भी नंबर बोलो एक इनमें से। इनमें से। अपना बताना है। तदपि चलति। किमपि वदतु, तदेव शुद्धं वक्तव्यम् इति नास्ति। इत्युक्ते किसी का भी नंबर बोल सकते हो आप। 10 अंकाः वक्तव्याः सन्ति। जी। हम्म, अष्ट सप्त पंच पंच चत्वारि हम्म, षट् हम्म, त्रीणि हम्म, चत्वारि हम्म, अष्ट नव। उत्तमम्। एवं वयं संख्यामपि वक्तुं शक्नुमः। अग्रे समयः अस्ति। समयः, टाइम, संस्कृतेन समयः। समयं श्वः पठामः। अस्तु, अद्य एतावत् पर्यन्तम् एव भवतु। अग्रे श्वः पठामः। अस्तु महोदय, पर्याप्त है आज के लिए? जी पर्याप्त है। पर्याप्त है ना? हाँ, अस्तु तर्हि सम्यक् अस्ति। अमूल्या जी, 3 डे का एक्सपीरियंस शेयर करो संस्कृत पठन करने का। जीवन में फर्स्ट टाइम संस्कृत रीडिंग एंड संस्कृत क्लास ज्वाइन किया ना आपने? तो 3 डे में आपको कैसा एक्सपीरियंस हुआ और क्या अनुभव हुआ, कैसा आपको बेनिफिट हुआ, और आपका क्या कहना चाहती हो आप इस विषय में? क्लास अथवा संस्कृत को किस रूप में देखना चाहती हो, देखती हो? जो लोग संस्कृत नहीं पढ़ते हैं आपकी कक्षा में, जिनको संस्कृत का इम्पोर्टेंस पता नहीं है, उनको आप कैसा समझाओगे? आपको क्या अनुभूति हुई, क्या अनुभव हुआ, वो बताइए। It is good to learn, sir. It is nice. It is easy to understand. It takes time to me to. It practice is very important. अभ्यास अत्यंतम महत्वपूर्ण। उत्तम। समीर जी, कहा अनुभव प्राप्त? जो विगत 3 दिवस में जो हमारे कक्षाएं हुए हैं उनका अनुभव काफी अच्छा था। हमने ऑनलाइन मोड में कक्षा की है, इसके पश्चात भी हमें काफी ऑफलाइन कक्षा के जो पार उसके पैरिटी बनाने का हमने प्रयास किया है, जो कि मेरे अनुसार हमने जितना हो सकता है उतना किया है, अच्छे से हो रही है। इसमें कुछ हम सुधार कर सकते हैं कि हमें अधिक सही लोगों को कैसे इंगेज करना है, अपने साथ बना के रखना पड़ेगा। लोगों को धैर्य होना चाहिए ना, विद्या प्राप्ति करने के लिए धैर्य। प्रथमं दिनम आगच्छति, वो सोचते हैं कि ये क्या ऐसा सा। अत्यंतम वैज्ञानिकः क्रमः अस्ति, वैज्ञानिकः क्रमः पठनस्य। तो जो धैर्य पूर्वक पढ़ता है, श्रद्धा पूर्वक पढ़ता है, उत्साह पूर्वक पढ़ता है, तस्य एव ज्ञानस्य प्राप्तिं सः एव करोति। श्रद्धावान लभते ज्ञानम। भगवत गीतायां भगवान श्री कृष्ण वदति कि ज्ञान प्राप्त करने का कौन अधिकारी है? तो बोले जो श्रद्धावान है, जिसकी विद्या के प्रति, ज्ञान के प्रति श्रद्धा है, वही ज्ञान को प्राप्त करता है। इसलिए बोले श्रद्धावान लभते ज्ञानम। तो श्रद्धा का अभाव है लोगों को, बहुत जल्दी चाहिए सब कुछ, ऐसा नहीं होता है। अभ्यास करना पड़ता है, समय देना पड़ता है, प्रैक्टिस करनी है। विद्या अभ्यासेन वर्धते,
विद्या कैसे बढ़ती है? अभ्यास से। अभ्यास। तो अभ्यास करना कोई नहीं चाहता, जी। मेहनत करना, परिश्रम करना कोई नहीं चाहता, और सोचते हैं ऐसे ही हो जाए, ऐसा कभी नहीं होता है ना। जी। ठीक है, दिव्यांशी जी, आपका कैसा अनुभव हो रहा है? दिव्यांशी जी भी कह रही थी ये तो फर्स्ट लेवल की कक्षा है, अब आपको 3 दिन में किस लेवल की कक्षा दिखाई दी है? दिव्यांशी जी, आप भी बताइए अपना अनुभव। बहुत अच्छा लगा, मतलब अच्छे से समझ में आ रहा है। क्या क्या नया देखा आपने इस कक्षा में? नया मतलब जो उच्चारण सही से नहीं हो पाता था, हम्म तो अब उच्चारण सही सीखने को मिल रहा है। हम्म तो अमूल्या जी, ये बात आपके लिए भी है। संस्कृत पढ़ने से, संस्कृत उच्चारण करने से हमारी भाषा शुद्ध होती है, हमारा जो प्रोनाउंसिएशन है, उच्चारण, वो शुद्ध होता है। ठीक है, ओके सर। ये सबसे बड़ा बेनिफिट है। तब आप जो संस्कृत पढ़ता है, संस्कृत की प्रैक्टिस करता है, संस्कृत स्पीकिंग की प्रैक्टिस, उससे क्या होता है, वो विश्व की किसी भी भाषा को सबसे शुद्ध बोल सकता है। अस्तु सर। अस्तु तर्हि शांति मंत्रेण समापयामः। ओम सर्वे भवन्तु सुखिनः। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः। सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु। सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। मा कश्चित् दुःखभाग् भवेत्। ओम शांति शांति शांतिः। ॐ शान्ति शान्ति शान्तिः। सर्वेभ्यः धन्यवादः। नमो नमः। शुभरात्रिः। पुनर्मिलामः। भवेत् तावत् शुभरात्रि। मंगलम्।